इदमस्माकं सुदिनं वर्तते यत् अद्य माननीयः चमूकृष्णशास्त्रिवर्यः अस्माभिः सह वर्तते. अद्य अस्माकं परिसरं प्रति आगतो वर्तते. विशिष्य शास्त्रिवर्यस्य परिचयः सर्वेषां कृते अस्ति एव. प्रधानतया उल्लेखनीयं चेत् यस्मिन् काले संस्कृतेन व्यवहारः, सामान्यः व्यवहारः संस्कृतेन भवितुमर्हति इति कल्पनापि अत्यन्तं लुप्तप्राया आसीत्, तस्मिन् काले अयं महोदयः अन्येपि केचन महोदयाः सम्भूय यत् लोकव्यवहारः, संस्कृतं न केवलं शास्त्रभाषा, सामान्यव्यवहारस्य भाषा अपि भवितुमर्हति, लोक सर्वेषां नित्यव्यवहारस्यापि भाषा भवितुमर्हति इति कल्पनामारभ्य तदनुसारं समग्रे जीवने प्रायेण 50 वर्षाणि इति मन्ये, तावान् कालः अस्यैव अनुवर्तने अथवा संस्कृतसम्भाषणम् इति आन्दोलनं यत् प्रसिद्धं, तस्मिन् आत्मानम् एषः नियोजयन्नस्ति. अतः सः महोदयः अद्य अस्माभिः सह वर्तते इति अस्माकम् अत्यन्तं सन्तोषस्य विषयः. महोदयमहं प्रीतिपूर्वकं स्वागतं व्याहरामि. नमस्ते. यत् अत्र भवान् इतः पूर्वमपि आगतः इति अहं मन्ये, किञ्च यत् परिसर यत् विश्वविद्यापीठमिदं प्रारब्धं तदनन्तरं प्रायः अयम् इदं भवतः प्रथमम् आगमनम् इति अहं चिन्तयामि. तस्मात् अत्र आगमनोत्तरं भवतः मनसि के भावाः उत्पन्ना अथवा भवतः अनुभवः कः, तद्विषये किञ्चित् विवृणोतु इति निवेदये. अयं चिन्मयविश्वविद्यालयः न केवलं भारते अपि तु विश्वे एव अपूर्वः विश्वविद्यालयः. दिस् इस् ए युनीक् यूनिवर्सिटि इन् द होल् वर्ल्ड्, नाट् ओन्लि इन् इण्डिया. अत्र प्राचीन अर्वाचीनयोः पूर्वपश्चिमयोः सङ्गमः अस्ति. हियर् इस् द कान्फ्लुयेन्स् आफ् एन्शियण्ट् अण्ड् मोडर्न्, ईस्ट् अण्ड् वेस्ट्. संस्कृतं संस्कृत लिटरेचर् इस् ए ट्रेषर् हौस् आफ् नालेज्, encompassing all walks of life, all walks of knowledge. Today, in the context of knowledge-driven globe, knowledge-driven technology, knowledge in Sanskrit literature atyanta upayogi asti. Atah asya vishwavidyalayasya yaha patyakramah asti. The courses being offered in this university is nowhere else available, and it is unique, and this will serve the demands of coming knowledge society. Atah samskrita pracharaya rashtra vikasaya bharatiya tattvanam bharatiya darshanasya adharena navabharata nirmanaya ye janaha apekshitaha तादृशजनानां विदुषां निर्माणे अयं चिन्मयविश्वविद्यालयः निश्चयेन सफलः भविष्यति. दिस् संस्कृतविश्वविद्यालय द ईश्वरगुरुकुलम् एण्ड् द बी ए एम् ए आचार्य सिलेबस् इयर् द होल् केम्पस्, इट् इस् रियलि ए माडेल् फार् नाट् ओन्लि संस्कृत इन्स्टिट्यूशन्स् बट् फार् इण्डियन् एजुकेशन् सिस्टम् इट् सेल्फ्. सो I hope this university would certainly produce such scholars, such people who will lead not only India, but they will lead the whole world. Bharatiya Darshana Kendrita Vishwe, Chinmaya Vishwavidyalaya Chhatraha, Vishwasya Bhavishya Nirmana Kartaraha Bhavishyanti Iti Mama Vishwasa. Dhanyavadaha Mahodaya, Yate Sadabhiprayaha Asmakam विश्वविद्यालयस्य विषये भवता प्रदर्शिताः अथवा अभिव्यक्ताः. इतोपि अहं किञ्चित् प्रष्टुमिच्छामि, यतः भवतः संस्कृतक्षेत्रे भवतः अनुभवः सुदीर्घकालिकः, विशिष्य संस्कृतक्षेत्रे न केवलं संस्कृतक्षेत्रे, भारतीयज्ञानपरम्पराः इण्डिक् नालेज् ट्रेडिशन्स् इति यत् कथ्यते, तस्मिन् क्षेत्रेपि भवतः अनुभवः महान् वर्तते. यत् संस्कृतस्य अथवा यत् अध्ययनम् औपचारिकं विश्वविद्यालयेषु वा माध्यमिकशालासु वा अथवा नान् फार्मल् एजुकेशन् अथवा यत् अनौपचारिकशिक्षणक्रमः यः वर्तते, एतेषु सर्वेषु अपि विषयेषु भवतः सर्वत्र प्रवासं कृत्वा तत्र तत्र चिन्तनानि कृत्वा अनुभवः महान् अस्ति. विशिष्य संस्कृतभारती इति इदानीं विश्वव्यापिनी या सङ्घटना वर्तते, तस्याः सङ्घटनायाः स्वरूपनिरूपाणे अपि भवतः योगदानं महद्वर्तते. तस्मात् तेन अनुभवेन
संस्कृतक्षेत्रे अथवा भारतीयज्ञानपरम्पराणां विषये इदानीं शिक्षणक्षेत्रे काः समस्याः सन्ति अथवा काः न्यूनताः सन्ति, यत् इतोपि उत्कर्षः कथं प्राप्तुं शक्यः इति भवतः यत् चिन्तनमस्ति तदाधारेण अस्माकं विश्वविद्यालयः कथं प्रवर्धेत अग्रे, यत्तु इदानीम् एतावता बहवः विश्वविद्यालयाः सन्ति, अयम् अपरः कश्चित् विश्वविद्यालयः इति भवितुं वयं तु नेच्छामः, अस्माकमपि यत् प्रतिष्ठापनस्य विश्वविद्यालयस्य लक्ष्यं तदेव अस्ति यत् किञ्चित् विशिष्टं स्यात् इति. तर्हि तद् वैशिष्ट्यम् अथवा किञ्चित् यत् यत् अधुना नास्ति तस्य पूरणे अस्माकं विश्वविद्यालयः कथं प्रवर्तेत, तद्विषये किञ्चित् मार्गदर्शनं वयं कामयामहे. योगस्य भाषा संस्कृतं, भगवद्गीतायाः भाषा संस्कृतं, वेदान्तस्य भाषा संस्कृतम्, आयुर्वेदस्य भाषा संस्कृतं, वेदानां भाषा संस्कृतम्, उपनिषदां भाषा संस्कृतं. बट् टिल् टुडे फ़र् लास्ट् 100-200 इयर्स् yoga is being offered through English, Vedanta is being offered through English, Gita is being offered through English or other languages. So all these Indic knowledge systems which are in Sanskrit are being offered through other languages. But Sanskrit will remain, Sanskrit will grow, this knowledge will remain and knowledge will grow or propagate only if it is taught and popularized through its language. That means Gita through Sanskritam, Vedantam through Sanskritam, Yoga through Sanskritam. So that should be the USP of this university. धन्यवादाः महोदय. इतोपि वयम् अग्रेपि भवतः मार्गदर्शनं वर्तते अथवा यः अनुभवः वर्तते तज्जन्यं मार्गदर्शनम् इतोपि वयं भाविनिकाले अपि वयं कामयामः. अतः विशिष्य यदागतमत्र अस्माभिस्सह भवतः यत् यः अनुभवः अथवा यत् मार्गदर्शनं यत् अत्र यः विनिमयः कृतः तद्विषये वयम् अस्माकं विश्वविद्यापीठं समग्रं वयं समग्रं कृतज्ञं वर्तते. अतः तत्पक्षतः अहं कृतज्ञतां निवेदयामि. धन्यवादाः. पुनः पुनः अत्र आगच्छतु इति निवेदयामि.